सिकत्याय च प्रभास्याय च नमः किग्गुंशीलाय च क्षयणाय च नमः कवर्दिने च पुलस्तये च नमः ईरिण्याय च प्रपथियाय च नमो व्रज्याय च गोष्ठ्याय च नमः सर्प्याय च गेष्याय च नमोर्धज्याय च निवेक्प्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुक्याय च हृदयाय च नमः पाग्गुसभियाय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णशदाय च नमः उद्गुरमालाय च अभिघ्नते च नम आखिदते च प्रखिदते च नम इखुकृतभोजन कृतविश्यवो नमो नमो वाकिरिकेभ्यो देवानागूहृदयेभ्यो नमो विचिन्मत्केभ्यो नमो विक्षिणत्केभ्यो नम आनिर्हतेभ्यः द्रापे अन्धसुष्पते दरिद्रनीललोहित आसां प्रजानामेकां पशूनां भैर्मारोङ्मोचनः किञ्चन ममता इमा रुद्राय तवसे कपर्दिने खेद्वीराय प्रवरामहे मती यथा श्याम सद्विपदे चतुष्पदे विश्वम्भुषं ग्रामे अस्मिन्ननातुरं जातेर्शिवा तनुः शिवा विश्वाः वेकजी शिवा ऋतस्य वेकजी तया नो मृडजीवसे परिणो रुद्रस्य हे त्रिभ्यनक्तु परद्वेगस्य दुर्मतिरघायोः अवस्थिरा मागावध्यस्तनुकमीढभस्तोकायतनयाय मृड मेरुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृतिं वसान आचर पिनाकं विभ्रदागहि विकृतरविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुहेतयो नमसमन्निवपन्तु ताः सहस्राणि सहस्रजो बाभोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृतिय संख्याता सहस्राणि जय रुद्रादिभूम्यां ते खाग्गुसहस्रयोजने वदनवानि धर्मसि यस्मिन् महत्करणमेन्तरिके भवादि ते खाग्गुसहस्रयोजने वदनवानि धर्मसि नीलग्रीवाः शितिकण्ठादिवग्गु रुद्रा उपसृताः ते खाग्गुसहस्रयोजने वदनवानि धर्मसि नीलग्रीवाः शितिकण्ठाः सर्वा अतः क्षमाचराः ते खाग्गुसहस्रयोजने वदनवानि धर्मसि जभ्रखे खुशक्पिञ्जरा नीलग्रीवा विलोहिताः ते खाग्गुसहस्रयोजने वदनवानि धर्मसि जय भूतानामधिपतयोभिषिकासः कपर्दिनः ते खाग्गुसहस्रयोजने वदनवानि धर्मसि जय पतां पतिरक्षय ऐलवृता आयुर्युधः ते खाग्गुसहस्रयोजने वदनवानि धर्मसि जय तीर्थानि प्रचरन्ति श्रेकाहस्तानि खङ्गिडः ते खाग्गुसहस्रयोजने वदनवानि धर्मसि जन्ने खुब्बिविधियन्ति पात्रे खुपिबतो जनान्न ते खाग्गुसहस्रयोजने वदनवानि धर्मसि जयेतावन्दशभूयाग्गु सशदिशो रुद्राभ्युतस्थिरे ते खाग्गुसहस्रयोजने वदनवानि धर्मसि नमोऽस्तु रुद्रेभ्यो जय दिविजय काम्बरे कमिकवा तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दशोधीचिर्दशोर्ध्वाः तेभ्यो नमोऽस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्मोशनोद्वेशितमे खाञ्जं वेदतमः नमोऽस्तु रुद्रेभ्यो जयन्तरिक्षे जय काम्बातैकवा तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दशोधीचिर्दशोर्ध्वाः तेभ्यो नमोऽस्तु तेनो वन्तु